अथाष्टमोऽध्यायः। राजोवाच ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यथा प्राह नारदो देवदर्शनः एतद्वेदितुमिच्छामि तत्त्वं वेदविदाम्बर हरेरद्भुतवीर्यस्य कथालोकसुमङ्गलाः कथयस्व महाभाग यताहम् अखिलात्मनि कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् शृण्वतः श्रद्धया नित्यम् गृणतश्च स्वचेष्टितम् कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानाम् भावसरोरुहम् धुनोति शमलम् कृष्णः सलिलस्य यथाशरत् धौतात्मा पुरुषः कृष्णपादमूलम् न मुञ्चति मुक्तसर्वपरिक्लेशः पान्तस्वशरणम् यथा यदधातुमतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीत् यदुदरात् पद्मम् लोकसंस्थानलक्षणम् यावानयम् वै पुरुष इयत्तावयवैः पृथक् तावानसाविति प्रोक्तः संस्तावयववानिव अजसृजति भूतानि
अजसृजति भूतानि भूतात्मा यदनुग्रहात् भूतात्मा यदनुग्रहात् भूतात्मा यदनुग्रहात् ददृशे येन तद्रूपम् ददृशे येन तद्रूपम् ददृशे येन तद्रूपम् नाभिपद्मसमुद्भवः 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 स चापि यत्र पुरुषो स चापि यत्र पुरुषो स चापि यत्र पुरुषो विश्वस्तित्युद्भवाप्ययः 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 मुक्त्वात्ममायाम् मायेशः मुक्त्वात्ममायाम् मायेशः मुक्त्वात्ममायाम् मायेशः शेते सर्वगुहाशयः शेते सर्वगुहाशयः शेते सर्वगुहाशयः पुरुषावयवैर्लोकाः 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 सपाला पूर्वकल्पिताः सपाला पूर्वकल्पिताः सपाला पूर्वकल्पिताः लोकैरमुष्यावयवाः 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 सपालैरिति शुश्रुमा सपालैरिति शुश्रुमा सपालैरिति शुश्रुमा यावान् कल्पो विकल्पो वा यावान् कल्पो विकल्पो वा यावान् कल्पो विकल्पो वा यथा कालो नुमीयते यथा कालो नुमीयते यथा कालो नुमीयते भूतभव्यभवच्छब्द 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 आयुर्मानं च यत्सतः आयुर्मानं च यत्सतः आयुर्मानं च यत्सतः कालस्यानुगतिर्यातु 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 लक्ष्यतेऽन्वीबृहत्यपि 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 यावत्यः कर्मगतयो यावत्यः कर्मगतयो यावत्यः कर्मगतयो यादृशीर्द्विजसत्तमाम् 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 यस्मिन् कर्म समावायो यस्मिन् कर्म समावायो यस्मिन् कर्म समावायो यथा येनोपगृह्यते यथा येनोपगृह्यते यथा येनोपगृह्यते गुणानाम् गुणिनाम् चैव गुणानाम् गुणिनाम् चैव गुणानाम् गुणिनाम् चैव परिणाममभीप्सताम् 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 भूपातालककुव्योम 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 ग्रहनक्षत्रभूभृताम् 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 सरित्समुद्रद्वीपानाम् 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 सम्भवश्चैतदोकसाम् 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 प्रमाणम् अण्डकोशस्य प्रमाणम् अण्डकोशस्य प्रमाणम् अण्डकोशस्य बाह्याभ्यन्तरभेदतः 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 महताम् चानुचरितम् महताम् चानुचरितम् महताम् चानुचरितम् वर्णाश्रमविनिश्चयः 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 युगानि युगमानम् च युगानि युगमानम् च युगानि युगमानम् च धर्मो यश्च युगे युगे धर्मो यश्च युगे युगे धर्मो यश्च युगे युगे अवतारानुचरितम् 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 यदाश्चर्यतमम् हरेः
यदाश्चर्यतमं हरेः यदाश्चर्यतमं हरेः दृणां साधारणो धर्मः दृणां साधारणो धर्मः दृणां साधारणो धर्मः सविशेषश्च यादृशः सविशेषश्च यादृशः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च श्रेणीनां राजर्षीणां च श्रेणीनां राजर्षीणां च धर्मकृच्छ्रेषु जीवताम् धर्मकृच्छ्रेषु जीवताम् धर्मकृच्छ्रेषु जीवताम् तत्त्वानां परिसंख्यानम् तत्त्वानां परिसंख्यानम् तत्त्वानां परिसंख्यानम् लक्षणं हेतुलक्षणम् लक्षणं हेतुलक्षणम् लक्षणं हेतुलक्षणम् पुरुषाराधनविधिः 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 योगस्याध्यात्मिकस्य च योगस्याध्यात्मिकस्य च योगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिः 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 लिङ्गभङ्गस्तु योगिनाम् लिङ्गभङ्गस्तु योगिनाम् लिङ्गभङ्गस्तु योगिनाम् वेदोपवेदधर्माणाम् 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 इतिहासपुराणयोः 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 सम्प्लवः सर्वभूतानाम् सम्प्लवः सर्वभूतानाम् सम्प्लवः सर्वभूतानाम् विक्रमः प्रतिसङ्क्रमः विक्रमः प्रतिसङ्क्रमः विक्रमः प्रतिसङ्क्रमः इष्टापूर्तस्य काम्यानाम् इष्टापूर्तस्य काम्यानाम् इष्टापूर्तस्य काम्यानाम् त्रिवर्गस्य जयो विधिः त्रिवर्गस्य जयो विधिः त्रिवर्गस्य जयो विधिः यश्चानुशायिनाम् सर्गः यश्चानुशायिनाम् सर्गः यश्चानुशायिनाम् सर्गः पाखण्डस्य च सम्भवः पाखण्डस्य च सम्भवः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च आत्मनो बन्धमोक्षौ च आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः व्यवस्थानं स्वरूपतः व्यवस्थानं स्वरूपतः यथात्मतन्त्रो भगवान् यथात्मतन्त्रो भगवान् यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया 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 विसृज्य वा यथा मायाम् विसृज्य वा यथा मायाम् विसृज्य वा यथा मायाम् उदास्ते साक्षिवद्विभुः उदास्ते साक्षिवद्विभुः उदास्ते साक्षिवद्विभुः सर्वम् एतच्च भगवन् सर्वम् एतच्च भगवन् सर्वम् एतच्च भगवन् पृच्छते मेनुपूर्वशः पृच्छते मेनुपूर्वशः पृच्छते मेनुपूर्वशः तत्त्वतोऽर्हस्युदाहर्तुम् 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 प्रपन्नाय महामुने प्रपन्नाय महामुने प्रपन्नाय महामुने अत्र प्रमाणम् हि भवान् अत्र प्रमाणम् हि भवान् अत्र प्रमाणम् हि भवान् परमेष्टि यथात्मभूः परमेष्टि यथात्मभूः परमेष्टि यथात्मभूः परे चेहानुतिष्ठन्ति परे चेहानुतिष्ठन्ति परे चेहानुतिष्ठन्ति पूर्वेषाम् पूर्वजैः कृतम् पूर्वेषाम् पूर्वजैः कृतम् पूर्वेषाम् पूर्वजैः कृतम् न मे सवः परायन्ति न मे सवः परायन्ति न मे सवः परायन्ति ब्रह्मन् अनशनादमि
ब्रह्मन् अनशनादमि ब्रह्मन् अनशनादमि पिबतो अच्युतपीयूषम् पिबतो अच्युतपीयूषम् पिबतो अच्युतपीयूषम् अन्यत्र कुपिताद्विजात् अन्यत्र कुपिताद्विजात् अन्यत्र कुपिताद्विजात् सूत उवाच सूत उवाच सूत उवाच स उपामन्त्रितो राज्ञाम् स उपामन्त्रितो राज्ञाम् स उपामन्त्रितो राज्ञाम् कथायामिति सत्पतेः कथायामिति सत्पतेः कथायामिति सत्पतेः ब्रह्मरादो भृशम् प्रीतो ब्रह्मरादो भृशम् प्रीतो ब्रह्मरादो भृशम् प्रीतो विष्णुरातेन संसदि विष्णुरातेन संसदि विष्णुरातेन संसदि प्राह भागवतम् नाम प्राह भागवतम् नाम प्राह भागवतम् नाम पुराणम् ब्रह्म संहितम् पुराणम् ब्रह्म संहितम् पुराणम् ब्रह्म संहितम् ब्रह्मणे भगवत्प्रोक्तम् ब्रह्मणे भगवत्प्रोक्तम् ब्रह्मणे भगवत्प्रोक्तम् ब्रह्मकल्प उपागते ब्रह्मकल्प उपागते ब्रह्मकल्प उपागते यद्यत्परीक्षिदृशवः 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 पाण्डूनाम् अनुपृच्छति पाण्डूनाम् अनुपृच्छति पाण्डूनाम् अनुपृच्छति आनुपूर्वेण तत्सर्वम् आनुपूर्वेण तत्सर्वम् आनुपूर्वेण तत्सर्वम् आख्यातुम् उपचक्रमे आख्यातुम् उपचक्रमे आख्यातुम् उपचक्रमे इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।